शेषाद्रिशेखर विभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्ध झनकार गीत निनदैः सह सेवनाय निर्यात्युपान्त सरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदग्नि विमथ्यमाने घोषालयेषु दधिमन्थन तीव्रघोषाः रोषात् कलिं वदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेश मित्र शतपत्र गतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादः।